भक्तिरव्यभिचारिणीं प्रारब्धं भुज्यमानस्य कथं भवति हे प्रभु। श्रीविष्णुर्वाच प्रारब्धं भुज्यमानो हि गीताभ्यासतः सदा समुक्तः सुखी लोके कर्मणानोपलिप्यते महापापादिपापानि गीताज्ञानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नलिनीदलमम्बुवत्। गीतायाः पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे देवाश्च ऋषयः योगिनः पन्नगाश्च गोपाला गोपिका वापि नारदोर्धव पार्षदे सह योजायते शीघ्रं यत्र गीता प्रवर्तते यत्र गीताभिचारश्च पठनं पाठनं स्मृतं तत्राहं निश्चितं हृदि निवसामि सदैव हि गीताश्रयेऽहं तिष्ठामि। गीता मे चोत्तमं गृहं गीताज्ञानमुपाश्रित्य त्रिलोकान् पालयाम्यहं। गीता मे परमा विद्या ब्रह्मरूपा न संशयः अर्धमात्राक्षराणित्या स्वानिर्वाच्य पदात्मिका चिदानन्देन कृष्णेन प्रोक्ता स्वमुखतोऽर्जुनन् वेदत्रयीपरानन्द तत्त्वार्थज्ञानसंयुता योष्टादशं जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदं पाठे समर्थः सम्पूर्णे ततोर्धं पाठमाचरेत् तदा गोदानयं पुण्यं लभते नात्र संशयः। त्रिभागं पठमानस्तु गङ्गास्नानफलं लभेत् षडंशं जपमानस्तु सोमयागफलं लभेत् एकाध्यायं तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेत् चिरम्। अध्यायं श्लोकपादं वा नित्यं यः पठते नरः स याति नरकां यावत् मन्वन्तरं वसुन्धरे। गीतायाः श्लोकदशकं सप्तपञ्चचतुष्टयं गौत्रीनेकं तदर्धं वा श्लोकानां यः पठे नरः चन्द्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवं। गीतापाठसमायुक्तः मृतो मानुषसामृदे गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमं। गीतेच्छुच्चारसंयुक्तः प्रियमाणो गतिं लभेत्। गीतार्धश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते। गीतार्धं जायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः। देहान्ते परमं पदं मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बसि स्नानं संसारमलनाशनं। गीतामाश्रित्य बहवः बुभुजोजनकादयः निर्धूतकल्मषालोके गीतायातः परं पदं ते शृण्वन्ति पठन्त्येव गीताशास्त्रमहर्निशं न ते वैमानुषाज्ञेया देवा एव न संशयः। ज्ञानाज्ञानकृतं नित्यम् इन्द्रियेज्यनिशं चेत् तत्सर्वं नाशमायाति गीतापाठेन कक्षणं दिक्तस्य ज्ञानमाचारं व्रतं चेष्टां तपोयशः। गीतार्थपठनं नास्ति मानवस्तत्परो जनः संसारसागरं घोरं तर्तुमिच्छति यो जनः। गीतानावं समारुह्य पारं याति सुखेन सह। गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् हृदा पाठो भवेत् तस्य श्रमयेव हृदाहृतः। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभाङ्गतिवाप्नुयात्। सूत उवाच माहात्म्यमेव गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम्। ॐ शान्तिः शान्तिः शान्तिः।